कृष्णस्य मायया सर्वानवयजामहे प्राणानां एकत्रिकं यच्च मे त्रयत्रिकं यच्च मे अस्पतिः नमो ब्रह्मणे त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव सर्वोऽयं प्रतिगृह्यताम् राजं कुलोवेनं सरलं पुराणं कविदाच्यन्तं चित्तं भोवायं प्रतिगृह्यताम् ओम ह्रीं तारासनगतिदां नरसिकां सौत्रेकलां विप्रदीं संवदनां परधारिणीं वरददा रौदां त्रयप्रज्वां मुन्दे पुस्तकवासमङ्कितराम् प्रभूषरां त्वरां त्वां भूरिं त्वरां परात्परां श्रीचित्रसञ्चालिं देवदेवतां नमः ओम वामाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रौद्रे नमः काल्ये नमः कलविकरण्ये नमः बलविकरण्ये नमः बलप्रवदन्ये नमः सर्वभूतरमण्ये नमः ब्रह्मण्ये नमः ओम गौर्ये नमः गन्धर्वसेविताय नमः विश्वगन्धाय नमः सुनगन्धाय नमः वरदाय नमः वायुरीश्वराय नमः ज्ञानगम्याय नमः प्रचेष्टाय नमः ज्ञानदाय नमः ज्ञानशिरहाय नमः सर्ववेदान्तसंवेद्याय नमः सत्याज्ञानन्दस्वरूपिणे नमः सर्वैश्वर्यप्रदाय नमः सर्वसौभाग्यदाय नमः श्रीपरमेश्वरी महादेव्यै नमो नमः ओम यस्य गुणावरूपाभ्यां या देवी सर्वमङ्गलां प्रियो संस्मरणात्तं तां सर्वतो जयमङ्गलं सर्वतो नित्यं शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते महादेव्यै नमः रुद्रपत्नी श्रीमहि तन्नो भूरिष्ठ प्रचोदयात्।